विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि सकाम्यया। न मे विदुः सुरगणा प्रभवं न महर्षयः। अहमादिर्देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्। असम्मूढसमर्थेषु सर्वपापैः प्रमुच्यते। बुद्धिज्ञानमनोमा क्षमा सत्यं प्रमक्षमा। सुखं दुःखं भवो भावो भयं पापयमेव च। अहिंसा समता तुष्टिः तपोदानं यशो यशः। भवन्ति भावभूतानां महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा। मद्भावा मनसा जाता येषां लोकाः प्रजा। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः। सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते। इति मत्वा भजन्ते मां बुद्धा भावसमन्विता। मच्चित्ता मद्गता प्राणा बोधयन्तः परस्परं। कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। येषां सततयुक्तानां भजतां प्रीतिपूर्वकं। ददामि बुद्धियोगं तं येन मामुपयान्ति ते। येषामेवानुकम्पार्थम् अहमज्ञानजं तमः। नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम्। आहुस्त्वामशयः सर्वे देवश्चैर्वनरस्तथा। आदो देवतो व्यासा स्वयं चैवाब्रवीषि मे। सर्वमेतद्भवं मन्ये मन्यां मनसि केशव। न हि ते भगवद्व्यक्तिं विदुर्देवानदानवाः। स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम। भूतभावनभूतेशा देवदेव जगत्पते। वर्तमानस्य शेषेण दिव्यायात्मविभूतयः। याभिर्विष्णुलोकान्तिष्ठति। कथं विद्यामहं योगिं तां सदा परिचिन्तयन्। येषु केषु च भावेषु चिन्तोऽसि भगवन्मया। विस्तारणात्मनो योगं विभूतिं च जनार्दन। भूया कथय तत्तेषु श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्यात्मविभूतया। प्राधान्यतः कुरु श्रेष्ठा नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुणाकेश सर्वभूताशयस्थितः। अहमादित्य मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णुः ज्योतिष्यमस्मि नक्षत्राणामहं शशी। वेदानां सामवेदोऽस्मि देवानामस्मि च स्वः। इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना। रुद्राणां शङ्करश्चास्मि विद्येशो यक्षरक्षसाम्। वसूनां पावकश्चास्मि मेरुशिखरिणामहम्। पुरोदशां मां विद्धि पार्थ बृहस्पतिम्। सेनानीनामहं चन्द्रः सरसामस्मि सागरः। महर्षीणां प्रभुरहं गिरमस्मैकमक्षरम्। यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः। अश्वत्थः सर्वभक्षाणां देवर्षीणां च नारदः। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। उच्चैः सहस्राणां विद्धि मामामृतोद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रं धेनुनामस्मि कामधुः। गजराजास्मि कन्दर्पः सर्वनामस्मि वासुकिः। अनन्तश्चास्मि नागानां वरुणो यादसामहम्। पितॄणामर्यमाचास्मि यमश्चर्यामामहम्। प्रह्लादश्चास्मि दैत्यानां कालत्रायकामहम्। मृगाणां च मृगेन्द्रो वैनतेयश्च दक्षिणः। पवनामस्मि रामस्य प्रभुकामकम्। शिष्यानामतलस्तास्मि श्रोतसामस्मि जाह्नवी। सर्गनामादिरन्तश्च मध्यं चैवाहमर्जुन। आध्यात्मविद्यानां वादप्रवदतामहम्। अक्षराणामकारो
यस्य च अहमेवाक्षयः कालो दाताहं विश्वतो मुखः नद्य सर्वहरश्चाहो उद्भवश्च भविष्यताम् कीर्तिपाठाक्षनारीणां प्रतिमेधादतिक्षमा तथा गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः यूतं जलेतामस्मिन् तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वतामहं रश्मीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासात् कविनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषता मौनं चावास्मि भूयानां यच्चापि सर्वभूतानां बीजं तदहमर्जुन अथ तस्ति विनाशयत्तराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परं तपः विषयोद्देशपूर्वोक्ते विभूते विस्तरो मया यद्विभूतिमत्सत्त्वं श्रीमदुर्जितमेव वा तत्तदेवावतत्सत्त्वं मम तेजो च सम्भवम् अथवा बहुनैतेन किं जातेन तवार्जुन शिष्टभ्याहमिदं कृत्यम् एकान्तेन जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।